त्वं हि दुर्गा दश प्रहरणधारिणी कमला कमलदलविहारिणी वाणी विद्यादायिनी नमामि त्वां नमामि कमलां अमलामतुलां सुजलां सुफलां मातरं वन्दे मातरम् शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरं वन्दे मातरम् वन्दे मातरम् वन्दे मातरम्। संस्कृत संगीत निर्झरी क्रमे विशिष्टां प्रस्तुतिम् आकर्ण्य संस्कृत गीत संगीतादि संबद्धैः मनोभावैः अवश्यं पूर्णाः स्युः तत्र भवन्तः सर्वे अपि। वार्तावली कार्यक्रमः एषः भवतां संस्कृत दर्शकानां शुभकामनाभिः सहयोगेन एव स्वकं सपादपञ्चशततमम् अङ्कम् आगामिनि सप्ताहे प्रस्तोष्यति। तदर्थमपि भवन्तः परामृशन्तु अथ अस्मान् वार्तावलीगणीयान् आज्ञापयन्तु पुनरागमनाय। स्वस्ति स्यात् नः वश्च। नमो नमः।